ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾವಿಂದು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಸ್ವಾಮಿಯವರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಓಂ ಸ್ಕಂದಾಯ ನಮಃ ಓಂ ಗುಹಾಯ ನಮಃ ಓಂ ಷಣ್ಮುಖಾಯ ನಮಃ ಓಂ ಫಾಲನೇತ್ರಸುತಾಯ ನಮಃ ಓಂ ಪ್ರಭವೇ ನಮಃ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ शिखिवाहाय नमः ॐ द्विषड्भुजाय नमः ॐ द्विषण्णेत्राय नमः ॐ शक्तिधराय नमः ॐ पिशिताशप्रभञ्जनाय नमः ॐ तारकासुरसंहारिणे नमः ॐ बलविमर्दनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः ॐ सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ सेनान्ये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शकरात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शभूताय नमः ॐ आहूताय नमः ओम पावकात्मजाय नमः ओम जृंभाय नमः ओम प्रजृंभाय नमः ओम उज्जलंभाय नमः ओम कमलासन नमः नम ओं एकणा नमः ओं द्विवर्णा नमः ओं त्रिवर्णा नम ओं सुमनोहराय नमः ओम चतुर्वर्णा नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ हहस्पतये नमः ॐ अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिग्ने नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ पटवे नमः ॐ वटुवेशभृते नमः ॐ पूष्णे नमः ॐ गभस्तये नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ अमेयात्मने नमः ॐ तेजोनिधये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परस्मै ब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट्सुताय नमः ॐ पुलिन्दकन्याभर्त्रे नमः ॐ महासारस्वतावृताय नमः ॐ आश्रिताखिलदात्रे नमः ॐ चोरघ्नाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ शिखिण्डिकृतकेतनाय नमः ॐ डम्भाय नमः ॐ परमडम्भाय नमः ॐ महाडम्भाय नमः ॐ वृषाकपये नमः ॐ कारणोपात्तदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणायामपारायणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ वीरज्ञाय नमः ॐ रक्तश्यामगाय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्राह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदाय नमः ಓಂ ವೇದ್ಯಾಯ ನಮಃ ಓಂ ಅಕ್ಷಯ ಫಲಪ್ರದಾಯ ನಮಃ ಇತಿ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಸಮಾಪ್ತ ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ತಿಳಿದುಕೊಂಡಿದ್ದೇವೆ ನಿಮಗೆಲ್ಲ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದರೆ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ ನಿಮ್ಮ ಫ್ರೆಂಡ್ಸ್ ಹಾಗೂ ಫ್ಯಾಮಿಲಿ ಜೊತೆ ಶೇರ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ನೀವಿನ್ನೊಂದು ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗದಿದ್ದರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಹಾಗೆ ಬೆಲ್ ಐಕಾನ್ನ ಕ್ಲಿಕ್ ಮಾಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು